अथ गायत्री कवचम्। ॐ अस्य श्री गायत्री कवचस्य ब्रह्मा ऋषिर्गायत्री छन्दः गायत्री देवता। ॐ भूबीजं भुवः शक्तिः स्वः कीलकम् गायत्री प्रीत्यर्थं पाठे विनियोगः। ध्यानम्। ॐ पञ्चवक्त्रां दशभुजां सूर्यकोटिसमप्रभां सावित्रीं ब्रह्मवरदां चन्द्रकोटिसुशीतलां त्रिनेत्रां स्थितवक्त्रां च मुक्ताहारविराजितां वराभयाङ्कुशकशा हेमपात्राक्षमालिकां शङ्खचक्राब्जयुगलं कराभ्यां दधतीं वरां स्थितपङ्कजसंस्थां च हंसारूढां सुखस्मितां ध्यात्वैवं मानसाम्भोजे गायत्री कवचं जपेत्। ॐ ब्रह्मोवाच विश्वामित्र महाप्राज्ञ गायत्री कवचं शृणु यस्य विज्ञानमात्रेण त्रैलोक्यं वशयेत्क्षणात्। सावित्री मे शिरः पातु शिखायां मृदेश्वरी ललाटं ब्रह्मदैवत्या भ्रुवौ मे पातु वैष्णवी कर्णौ मे पातु रुद्राणि सूर्या सावित्रिकाम्बिके गायत्री वदनं पातु शारदा दशनच्छदौ द्विजान् यज्ञप्रिया पातु रसनायां सरस्वती साङ्ख्यायनी नासिकां मे कपोलौ चन्द्रहासिनी चिबुकं वेदगर्भा च कण्ठं पात्वघनाशिनी स्तनौ मे पातु इन्द्राणि हृदयं ब्रह्मवादिनी उदरं विश्वभोक्त्री च नाभौ पातु सुरप्रिया जघनं नारसिंही च पृष्ठं ब्रह्माण्डधारिणी पार्श्वौ मे पातु पद्माक्षी गुह्यं गोगोप्त्रिकावतु ऊर्वोरोङ्काररूपा च जान्वोः सन्ध्यात्मिकावतु जङ्घयोः पातु अक्षोभ्या गुल्फयोर्ब्रह्मशीर्षका सूर्यापदद्वयं पातु चन्द्रापादाङ्गुलीषु च सर्वाङ्गं वेदजननी पातु मे सर्वदा नघा। इत्येतत् कवचं ब्रह्मन् गायत्र्याः सर्वपावनं पुण्यं पवित्रं पापघ्नं सर्वरोगनिवारणं त्रिसन्ध्यं यः पठेद् विद्वान् सर्वान् कामान् वाप्नुयात्। सर्वशास्त्रार्थतत्त्वज्ञः स भवेद् वेदवित्तमः सर्वयज्ञफलं प्राप्य ब्रह्मान्ते समवाप्नुयात्। प्राप्नोति पाठमात्रेण पुरुषार्थांश्चतुर्विधान्। श्रीविश्वामित्रसंहितोक्तं गायत्री कवचम्।